करुणाकर दीनबन्धो श्रीपार्वती समुख पङ्कज पद्मबन्धो श्रीसादिदेव गणपूजित पादपद्मा वल्ली सनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदु पङ्कज मञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीत कीर्ते वल्ली सनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्त कामा श्रुत्यागम प्रणव वाच्य निज स्वरूपा वल्ली सनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डली सधरतुण्ड शिखीन्द्रवाहा वल्ली सनाद मम देहि करावलम्बम्। देवादिदेव रथमण्डल मध्य वेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्ली सनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्त किरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामर बृन्दवन्द्या वल्ली सनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथा वल्ली सनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोग कलुषीकृत दुष्टचित्तम् सिक्त्वा तु मामवकलाधर कान्तिकान्त्या वल्ली सनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वती समुख पङ्कज पद्मबन्धो श्रीसादिदेव गणपूजित पादपद्मा वल्ली सनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदु पङ्कज मञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीत कीर्ते वल्ली सनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्त कामा श्रुत्यागम प्रणव वाच्य निज स्वरूपा वल्ली सनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डली सधरतुण्ड शिखीन्द्रवाहा वल्ली सनाद मम देहि करावलम्बम्। देवादिदेव रथमण्डल मध्य वेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्ली सनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्त किरीटहारा केयूरकुण्डललसत्कवचाभिरामम्। हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीसादिदेव गणपूजितपादपद्मा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिलरोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणववाच्य निजस्वरूपा वल्लीसनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डलीसधरतुण्ड शिखीन्द्रवाहा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेव रथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम्। हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीसादिदेव देवगणपूजितपादपद्मा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणव वाच्य निजस्वरूपा वल्लीसनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डलीसधरतुण्ड शिखीन्द्रवाहा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीसादिदेवगणपूजितपादपद्मा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणव वाच्य निजस्वरूपा वल्लीसनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डलीसधरतुण्ड शिखीन्द्रवाहा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद। सनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीसादिदेव गणपूजितपादपद्मा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिलरोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणववाच्य निजस्वरूपा वल्लीसनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डलीसधरतुण्ड शिखीन्द्रवाहा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेव रथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीसादिदेव गणपूजितपादपद्मा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणव वाच्य निजस्वरूपा वल्लीसनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डलीसधरतुण्ड शिखीन्द्रवाहा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीसादिदेव गणपूजितपादपद्मा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणव वाच्य निजस्वरूपा वल्लीसनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डलीसधरतुण्ड शिखीन्द्रवाहा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीसादिदेव गणपूजितपादपद्मा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेवनुत देवगणादिनाथा देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणव वाच्य निजस्वरूपा वल्लीसनाद मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाने श्रीकुण्डलीसधरतुण्ड शिखीन्द्रवाहा वल्लीसनाद मम देहि करावलम्बम्। देवादिदेव रथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाद मम देहि करावलम्बम्। हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामरबृन्दवन्द्या वल्लीसनाद मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथा वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्यष्टकमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति। इति श्री सुब्रह्मण्याष्टकम्।